नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी भूतपूर्व मुख्यमन्त्रिणः श्री पिनराई विजयन् महोदयस्य भवनेषु एन्फोर्स्मेंट डायरेक्टरेट अथवा ईडी संघस्य द्रुतपरिशोधना पश्चात्तले प्रकोपितानां CPM प्रवर्तकानां प्रतिषेधः अक्रमासक्तः अजायत। अनन्तपुरी देशे श्री पिनराई विजयन् महोदयस्य बेकरी संगम देशे भाटिकागृहं पुरतः वरिष्ठनेतॄणां नेतृत्वे एव प्रतिषेधः। श्री पिनराई विजयन् महोदयस्य भवनेषु CMRL कार्यालयम् अभिभाव्य दशसु केन्द्रेषु एव द्रुतपरिशोधना अचलत्। अस्मिन् व्यवहारे ईडी संघस्य अन्वेषण विषये उच्चन्यायालयस्य अनुमतेः पश्चात्तले एव द्रुतपरिशोधना। रोषाकुलाः प्रतिषेधकाः CPM प्रवर्तकाश्च प्रधानमन्त्रिणं श्री नरेन्द्रमोदी महोदयं केरळमुख्यमन्त्रिणं श्री VD सतीशन् महोदयं च विरुद्ध्य मुद्रावाक्यानि आह्वयन्ति स्म। कण्णूर् जिल्लायाः वर्तमानस्य प्रशस्त कोट्टियूर् पेरुमाळ् देवालयस्य वैशाख महोत्सव समारम्भः 26 वर्षे मे मासस्य 29 दिनात् नेय्याट्टम् इति आचारात् आरभ्य जून् मासस्य 24 दिने आहत्य 28 दिनानि तृक्कलशाट्टमिति आचारात् परं समाप्तं भविष्यति। मे मासस्य 30 दिने अर्धरात्रौ आरभ्य जून् मासस्य 20 दिनं मध्याह्नं यावत् स्त्रीणां प्रवेशनानि सन्ति। प्रधान उत्सवदिनानि च जून् मासस्य 5 दिने तिरुवोणमाराधना, 7 दिने इळनीर् वेप्प्, 8 दिने अष्टमी आराधना, 10 दिने इळनीराट्टं, रेवती आराधना, 14 दिने रोहिणी आराधना च प्रधान उत्सवदिनानि सन्ति। धन्यवादः।